श्रीगुरुभ्यो नमः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। इन्द्रश्चन्द्रः काशकृत्स्नापि शली शाकटायनः पाणिन्यमरजैनेन्द्राः जयन्त्यष्टादिशाब्दिकाः। अष्ट व्याकरणशास्त्रोपज्ञाताराः स्मर्यन्ते। तेषु पाणिनिमहर्षेः शास्त्रमेव वेदाङ्गत्वेन प्रसिद्धं परमं प्रमाणं च। पाणिनिमहर्षिः अष्टाध्यायी नामकं व्याकरणशास्त्रग्रन्थं रचयामास। अल्पाक्षरमसन्दिग्धं सारवद्विश्वतोमुखम् अस्तोभमनवद्यं च सूत्रं सूत्रविदो विदुः इति सूत्रलक्षणं पाणिनीयेषु सूत्रेषु सम्यक् समन्वयति। तस्यैतस्य अष्टाध्यायी नामकस्य व्याकरणशास्त्रग्रन्थस्य उपरि कात्यायननाम मुनिः वार्तिकग्रन्थं प्रणिनाय उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञामनीषिणः इति वार्तिकलक्षणम्। यद्यपि बहुभिः मुनिभिः पाणिनीयशास्त्रस्योपरि वार्तिकग्रन्थाः प्रणीताः, तथा हि महाभाष्ये ते तत्र स्मर्यन्ते। सौनागवार्तिकग्रन्थः, भारद्वाजीयवार्तिकग्रन्थः, रोष्ट्रीयवार्तिकग्रन्थः इत्येवं। तथापि तेषु सर्वेष्वपि वार्तिकग्रन्थेषु श्रेष्ठः भवति कात्यायनमुनेः वार्तिकग्रन्थः इति दृष्ट्वा तं वार्तिकग्रन्थं प्राधान्येन समाश्रित्य पुरस्कृत्य पाणिनीयव्याकरणशास्त्रग्रन्थस्य भाष्यं भगवता पतञ्जलिमुनिना प्रणीतम्। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञा मनीषिणः। पाणिनिमहर्षिणा यदुक्तं यद् अनुक्तं यच्च दुरुक्तं तत्सर्वं वार्तिककृता विचारितं। तानि वार्तिकानि तेनैव येन क्रमेण प्रवर्तन्ते तेनैव क्रमेण एकैकं वार्तिकं पुरस्कृत्य भाष्यकृता तत्र विचारणा प्रवर्तिता। सूत्रार्थो वर्ण्यते यत्र पदैः सूत्रानुसारिभिः स्वपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः इति भाष्यलक्षणं प्रसिद्धम्। यद्यपि एवं लक्षणं वर्तते तथापि भाष्यग्रन्थशैली पर्यालोचनया अवगम्यते यत् सम्भाषणरूपं भवति। तथा च भाषणात्मकस्य ग्रन्थस्य भाष्यमिति नामधेयम् आगतम् इति वक्तुं शक्यते। न केवलं पतञ्जलिभाष्ये अपि तु मीमांसाभाष्ये सर्वेषु भाष्येषु इयं भाषणशैली
द्रष्टुं शक्यते। तस्मादेव प्रश्नोत्तररूप भाषणरूपं भवति इति कृत्वा ईदृशानां ग्रन्थानां भाष्यमिति संज्ञा आगता। भगवतः पतञ्जलेः भाष्यं महाभाष्यमिति शब्देन व्यवह्रियते। व्याकरणमहाभाष्यमिति पृथक् वक्तव्यं नास्ति। लोके एतदेकमेव भाष्यं यत् महाभाष्यम् इति महच्छब्दविशेषणत्वेन जनाः स्वीकुर्वन्ति। तस्य महत्त्वं न केवलं वैपुल्यदृष्ट्या अपि तु तत्र निहितस्य विषयस्य गाम्भीर्यादपि इदं भाष्यं महत्त्वयुक्तं विद्यते। अलब्धगाधे गाम्भीर्याद् उत्तान इव सौष्ठवात् इत्येवं भर्तृहरिणा वाक्यपदीये भाष्यं स्तुतं विद्यते। अलब्धगाधे गाम्भीर्यात् उत्तान इव सौष्ठवात्। महाभाष्ये या भाषा या शैली दृश्यते, यद्यपि तद्दर्शनेन अत्यन्तं सुष्ठु वर्तते, महाभाष्यम् अत्यन्तं सरलं वर्तते, स्ववगमं विद्यते इति कश्चित् चिन्तयेत्, तथापि यः तत्र प्रविशति प्रवेशात् परं सः अवगच्छति यत् अत्यन्तं गम्भीरं वर्तते। अलब्धगाधे गाम्भीर्यात्। गाधो नाम तत्र जले अधस्तात् विद्यमानः तलप्रदेशः गाधः इत्युच्यते। महाभाष्यस्य गाम्भीर्यं कियदिति तत्प्रवेशनेनैव अवगन्तुं शक्यते। तथा च इदम् अत्यन्तं महत्त्वपूर्णं महाभाष्यम्। एवं पाणिनिः, कात्यायनः, पतञ्जलिः इति त्रयो मुनयः, त्रयाणां मुनीनां नाम्नि इदं संस्कृतव्याकरणं प्रथितम्। एतदेव मुनित्रयव्याकरणमित्युच्यते, त्रिमुनिव्याकरणमित्युच्यते। एतदेव परमप्रमाणभूतं संस्कृतस्य व्याकरणं भवति। भगवान् पाणिनिश्च महेश्वरात् तपसा वर्णसमाम्नायमधिगत्य तदाधारेण स्वकीयं शास्त्रं रचयामास इति स्मर्यते। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः इत्येवं पाणिनिस्तुतिरूपे अस्मिन् श्लोके अयं विषयः उक्तः। वार्तिकग्रन्थः सिद्धे शब्दार्थसम्बन्धे इत्येवम् आरभ्यते। महाभाष्यग्रन्थश्च अथ शब्दानुशासनम् इत्येवम् आरभ्यते। वृद्धिरादैचीति वृद्धिशब्देन पाणिनिः स्वकीयं शास्त्रम् आरब्धवान्। मङ्गलादीनि, मङ्गलमध्यानि, मङ्गलान्तानि च शास्त्राणि प्रथन्ते। वीरपुरुषकाणि भवन्ति आयुष्मत्पुरुषकाणि, अध्येतारश्च वृद्धियुक्ता यथा स्युः इत्येवं सर्वेपि अमी मुनयः स्वं स्वं ग्रन्थं मङ्गलात्मकेन शब्देन प्रारेभिरे। तत्र वृद्धिशब्देन पाणिनिः स्वं शास्त्रम् आरब्धवान्। सिद्धे शब्दार्थसम्बन्धे इत्येवं सिद्धशब्दं प्रयुञ्जानः वार्तिककारोऽपि सम्यगेव मङ्गलम् आचरत्। महाभाष्यकारश्च अथ शब्दानुशासनम् इत्येवम् अथशब्देन भाष्यं प्रारभे। ओङ्कारश्च अथशब्दश्च
द्वावेतौ ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तस्मान् माङ्गलिका उभौ इति प्रमाणं विद्यते। तथा च अत्यन्तं माङ्गलिकेन अथशब्देन महाभाष्यं प्रारब्धमिति कृत्वा अस्य महाभाष्यस्य अध्येतारः अपि मङ्गलं प्राप्स्यन्ति। तादृशमिदं महाभाष्यम् अधिकृत्य आभाणकं विद्यते। महाभाष्यं वा पाठनीयं, महाराज्यं वा पालनीयं। महाराज्यस्य महतः राज्यस्य पालने यावान् क्लेशः यावत् महत्त्वं विद्यते तावान् क्लेशः तावच्च महत्त्वं महाभाष्यस्य अध्यापनेऽपि विद्यते। महाराज्यस्य शासने पालने यः एव शक्नोति अथवा तदर्थं या सूक्ष्मेक्षिका जागरूकता अपेक्षिता सा जागरूकता महाभाष्यस्य अध्यापनेऽपि अपेक्षिता, अध्ययनेऽपि महती श्रद्धा अपेक्षिता। महाभाष्यकारः पतञ्जलिः सहस्रशीर्ष्णः आदिशेषस्य अवतारभूतः इत्यपि ऐतिह्यं वर्तते। तस्य ऐतिह्यस्य इदं तात्पर्यं यत् सहस्रशीर्ष्णः आदिशेषस्य सहस्रं शिरांसि आदिशेषस्य विद्यन्ते। तत्र एकैकमपि शिरः एकैकया रीत्या चिन्तयति। एवं महाभाष्यकारोऽपि यस्य सहस्रधा चिन्ताः भवन्ति, युगपदेव सहस्रधा चिन्ता भवति, यः तथा बहुधा चिन्तयितुं प्रभवति तादृशः महापुरुष एव पाणिनेः सूत्राणां यथावत् विचारणे प्रभुः। तदेतत् महाभाष्य अध्ययनेन महाभाष्य अवलोकनेन वयं ज्ञातुं शक्नुमः। एकैकं सूत्रं तस्य यावन्ति वार्तिकानि, वार्तिकानाम् उक्तानुक्त दुरुक्त चिन्तासु कियतीव श्रद्धा कर्तव्या, तत्सर्वं सहस्रशीर्ष्णः अवतारभूतः पतञ्जलिः इति ऐतिह्यात् अवगन्तुं शक्यते। एका दृष्टिः न अलं, सहस्रं दृष्टयः अपेक्षिताः, अन्यथा महाभाष्यस्य अवगमने क्लेशो भवेत्। एकदेशीभाष्यं, सिद्धान्तिभाष्यं, पूर्वपक्षिभाष्यम् इत्येवं सिद्धान्ति एकदेशीभाष्यम् इत्येवं प्रश्नाः उत्तराणि, कः एतत् पृच्छति, कस्य एतत् उत्तरम् इत्येवं विविच्य ज्ञाने अत्यन्तं क्लेशो भवति, अत्यन्तं सङ्कीर्णता भवति। अत एव महाराज्यस्य पालने यावत् बुद्धिवैभवम् अपेक्षितं ततोप्यधिकं बुद्धिवैभवम् अपेक्षितं महाभाष्यस्य अध्यापने इत्युच्यते। वयं महाभाष्य अध्ययनम् आरभामहे। महाभाष्यस्य 84 आह्निकानि विद्यन्ते। महती काचित् सभा सम्भावनीया, तस्यां सभायाम् अध्यासने महाभाष्यकारः पतञ्जलिः विराजते इति भावनीयम्। तत्र सभायां बहवः ऋषयः, बहवः शिष्याः,
अधीतव्याकरणाः, अधीयमानव्याकरणाः, ज्ञातैकदेशाः, एवं बहुविधाः तत्र सभायां सभ्याः विद्यन्ते। तस्यां सभायाम् अष्टाध्यायीनामकं व्याकरणशास्त्रं तत्र विचारविषयः एकैकस्मिन् दिने प्रातरारभ्य सायं पर्यन्तम् अनुस्यूततया पाणिनिव्याकरणविचारः प्रवर्तते स्म। तत्र प्रातरारभ्य सायं पर्यन्तं यावान् भागः तत्र विचारितः स भागः एकम् आह्निकम् इति व्यवह्रियते। एवं 84 दिवसैः अहोभिः निष्पन्नमिदं महाभाष्यम्। तस्यैतस्य महाभाष्यस्य महतः भाष्यस्य 9 आह्निकेषु अष्टाध्याय्याम् 8 अध्यायेषु प्रथमे अध्याये 4 पादेषु प्रथमपादः एव विचारितः। प्रथमे अष्टाध्याय्यां प्रथमाध्याये प्रथमे पादे प्रायः 270 वा 370 वा सूत्राणि सन्ति। तावतां विचारार्थं 9 दिनानि उपयुक्तानि। 9 दिनैः तत्र विचारिताः विषयाः तत्र विचारितानि सूत्राणि अस्माभिः अधीयन्ते चेत् कियद्भिर्दिवसैः, कियद्भिर्मासैः, कियद्भिर्वा वर्षैः तत् साधयितुं शक्यते इति आलोच्यते चेत् ज्ञातुं शक्यते भाष्यस्य महत्त्वम्। तत्र प्रथमे दिने सर्वस्य मुनित्रयव्याकरणस्य उपोद्घातरूपम् आह्निकं भवति। तदिदम् उपोद्घातरूपम् आह्निकं पस्पशाह्निकम् इति प्रसिद्धम्। द्वितीयम् आह्निकं प्रत्याहाराह्निकं भवति। तत्र द्वितीये आह्निके अय्युण् ऋक् इत्यादीनि 14 सूत्राणि विचारितानि। तृतीयादाह्निकादारभ्य वृद्धिरादैचित्य इति एकैकं सूत्रमादाय तत्र विचारः प्रवर्तितः, भाष्यं प्रवर्तितम्। प्रथमे पस्पशाह्निके व्याकरणशास्त्रस्य प्रयोजनस्य प्रयोजनानि। तत्र व्याकरणम् इति पदस्य अर्थः, सिद्धे शब्दार्थे सम्बन्धे इति वार्तिकम्। एवं तत्र बहवो विषयाः विचारिताः सन्ति। सर्वेप्यमी विषयाः पस्पशाह्निके निरूपिताः। व्याकरणशास्त्रस्य उपोद्घातरूपो भवति। तत्र एवं महाभाष्यम् आरभ्यते। अथ शब्दानुशासनम्। अथेति मङ्गलार्थम् इत्युक्तम्। शब्दानुशासनं किञ्च अथेत्ययं शब्दः अधिकारार्थप्रयुज्यते। शब्दानुशासनं नाम शास्त्रम् अधिकृतं वेदितव्यम् इति स्वयमेव अस्य वाक्यस्य व्याख्यानं भाष्यकृता कृतम्। तथा च अथ शब्दस्य मङ्गलार्थत्वम् इत्येव नास्ति, किन्तु शब्दानुशासनं नाम यत् शास्त्रं तद् अधिकृतं वेदितव्यं। शब्दानुशासनं नाम शास्त्रम् आरब्धं वेदितव्यं। शब्दानुशासनस्य व्याकरणशास्त्रस्य आरब्धत्वम् अथ शब्देन द्योत्यते। तत्र शब्दानुशासनम् इति शब्दानाम् अनुशासनं शब्दानुशासनम् इति षष्ठी समासः। अनुशिष्यन्ते व्युत्पाद्यन्ते साधुशब्दाः अनेनेति
अनुपूर्वकात् शासु अनुशिष्टौ इत्यस्मात् धातोः करणे ल्यूटि अनुशासनम् इति पदं निष्पन्नं। शब्दानाम् अनुशासनं शब्दकर्मिकायाम् अनुशासनक्रियायां करणभूतम् इदं शास्त्रम्। इतः प्रभृति यद् अनुक्रम्स्यते तद् शब्दान् अधिकृत्य शब्दानां साधुत्वम् अधिकृत्य प्रवर्तमानम् अनुशासनं भवति इति वेदितव्यम् इत्येवम् अथ शब्दानुशासनम् इति प्रथमवाक्यस्य आशयः भवितुमर्हति। अथेत्ययं शब्दः अधिकारार्थः प्रयुज्यते इति स्वयमेव भाष्यकारः सूत्रार्थो वर्ण्यते यत्र पदैः सूत्रानुसारिभिः इति एकस्वभावः भाष्यस्य। स्वपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः इति स्वपदवर्णनात्मकमपि भवति भाष्यं। भाष्ये तत्र तत्र स्वपदान्यपि वर्ण्यन्ते व्याख्यायन्ते। तदनुसारेण अथ शब्दानुशासनम् इति स्वकीयं वाक्यं विव्रियते। अथेत्ययं शब्दः अधिकारार्थः प्रयुज्यते न तु आनन्तर्य अर्थः। अन्यत्र शास्त्रेषु आरम्भे पठितस्य अथशब्दस्य अन्यो अर्थः भवितुमर्हति। अत्र तु अथशब्दः न आनन्तर्यस्य बोधकः अपि तु अधिकारार्थः प्रयुज्यते। शब्दानुशासनं नाम शास्त्रम् अधिकृतं वेदितव्यम् इत्ययं विषयः अथशब्देन तत्र प्रत्येतव्यः इत्येव। शब्दानुशासनं नाम शास्त्रम् अधिकृतं वेदितव्यम्। अधिकारः इत्यस्य प्रस्तावः इत्यर्थः। शब्दानुशासनं नाम शास्त्रम् अधिकृतं शब्दानुशासनं प्रस्तूयते। तत्र शब्दानुशासनं प्रस्तूयते इति कथनस्य स्थाने अथ शब्दानुशासनम् इति वाक्यान्तरं प्रयुज्यते। तत्र प्रस्तूयते, प्रारभ्यते, अधिक्रियते इत्येवं क्रियापदं न प्रयुज्यते। प्रयुज्यते चेत् योऽर्थः स एव अर्थः अथ इत्यस्य अव्ययस्य प्रयोगे सति बुध्यते, मङ्गलार्थमपि भवति। एवञ्च इदं शास्त्रम् अथशब्देन आरभ्यते। एवम् आरभ्यमाणम् अस्माकं सर्वेषां मङ्गलाय भवतु इति आशास्महे। तत्र शब्दानुशासनं शब्दानाम् अनुशासनम् इति षष्ठीसमासः इत्युक्तं। तत्र संशयः केषां शब्दानां। शब्दाः इत्युक्ते त्रिविधाः भवितुमर्हन्ति। काकादीनां ये ध्वनयः तेऽपि शब्दाः एव भवन्ति। किञ्च वर्णात्मकाः अस्मदादीनां लौकिकाः शब्दाः, किञ्च वैदिकाः शब्दाः इत्येवं बहुविधाः शब्दाः भवन्ति। तत्र केषां शब्दानाम् अनुशासनार्थम् इदं शास्त्रम् आरभ्यते इति संशयो जायेत। तदर्थमुच्यते केषां शब्दानाम् इति कश्चित् पृच्छति। तत्र उत्तरं लौकिकानां वैदिकानां च। काकादीनां शब्दाः न अनुशासनविषयाः इति सर्वे जानन्त्येव। लौकिकानां वैदिकानां च। तत्र लौकिकास्तावत् गौः, अश्वः, पुरुषः, हस्ती, शकुनिः, मृगः, ब्राह्मणः इत्यादयः ये शब्दाः प्रयोगे विद्यन्ते ते सर्वे शब्दाः लौकिकाः शब्दाः भवन्ति। वैदिकाः खल्वपि वैदिकाः अपि शब्दाः सन्ति। शन्नो देवीरभिष्टये, इषेत्वोर्जे त्वा, अग्निमीळे पुरोहितम्, अग्न आयाहि वीतये इत्येवमादीनि वैदिकानि वाक्यानि वैदिकशब्दाः भवन्ति। तत्र शन्नो देवीरभिष्टये इति इदं वाक्यम् अथर्ववेदस्य प्रथमं वाक्यं भवति। इषेत्वोर्जे त्वा इति यजुर्वेदस्य प्रथमं वाक्यम्। अग्निमीळे पुरोहितम् इति च ऋग्वेदस्य आरम्भः भवति।
शन्नो देवीर अग्न आयाहि वीतये इति सामवेदारम्भवाक्यम्। ऐतिहासिकाः वदन्ति यतः वैदिकान् शब्दान् उदाहरता भाष्यकृता प्रथमं अथर्ववेदवाक्यं प्रथमम् उद्धृतम्, अतः भाष्यकारः भगवान् पतञ्जलिः अथर्ववेदीयः इति अभिप्रयन्ति। अन्यथा ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति चतुर्णां वेदानां क्रमः, तदनुसारेण अग्निमीळे पुरोहितं ईशेत्वोर्जेत्वा अग्न आयाहि वीतये शन्नो देवीरभिष्टये इत्युदाहर्तव्यमासीत्। तथा अकृत्वा यद् प्रथममेव अथर्ववेदवाक्यम् उद्धृतं तेन विज्ञायते महाभाष्यकारः पतञ्जलिः अथर्ववेदीयः इति इदम् अनुमानं। भवतु लौकिकाः शब्दाः सन्ति, वैदिकाः शब्दाः सन्ति। तत्र लौकिकाः शब्दाः गौः, अश्वः, पुरुषः इत्येवं पदरूपाः उदाहृताः। वैदिकाः शब्दाश्च वाक्यरूपाः उदाहृताः। तत्र किं कारणं? वेदे वाक्यानां या आनुपूर्वी विद्यते, यः पदानां क्रमः विद्यते, तेनैव क्रमेण ते उच्चारणीयाः इति भवति सम्प्रदायः। तत्र पदप्रकृतिसंहिता इति विद्यते। वाक्यमेव वस्तुतः वेदः, तत्र वाक्यमेव शब्दः। ततः पदानाम् अपोद्धारः क्रियते, अपोद्धृताः शब्दाः भवन्ति। तत्र शम् इति एकं पदं, नः इति द्वितीयं पदं, देवीः इति कश्चित् शब्दः इत्येवं पदपाठे उदाह्रियमाणे यद्यपि वैदिकानि पदानि उदाहृतानि भवन्ति, तथापि साक्षात् वैदिकाः शब्दाः उदाहर्तव्याः इति कृत्वा वाक्यरूपा एव शब्दाः उदाहृताः। तेन वाक्यमेव शब्दः, शब्दानुशासनम् इत्यत्र शब्दो नाम वाक्यम् इत्यपि परमार्थतः वाक्यमेव शब्दः। एकैकस्य वाक्यस्य अपोद्धारे क्रियमाणे सति पदात्मकाः शब्दाः लभ्यन्ते। एकैकस्य पदस्य पुनरपोद्धारे क्रियमाणे सति प्रकृतयः प्रत्ययाः च प्रकृतिरूपाः प्रत्ययरूपाश्च शब्दाः लभ्यन्ते इत्येवं स्थितिः। एवञ्च लौकिकानां वैदिकानां च शब्दानाम् अनुशासनरूपमिदं पाणिनीयं व्याकरणं। यतः अस्मिन् शास्त्रे उभये वैदिका अपि शब्दाः लौकिका अपि शब्दाः अनुशिष्यन्ते, अत एव इदमेव व्याकरणं तत्र वेदाङ्गव्याकरणम् इत्यपि स्वीक्रियते। अन्येषाम् आचार्याणां मुनीनां व्याकरणेषु लौकिकाः शब्दाः अनुशिष्यन्ते अथवा वैदिका एव शब्दाः अनुशिष्यन्ते। सर्ववेदपारिषदं हि इदं शास्त्रम् इत्येवं पाणिनीयं व्याकरणं भाष्यकृतैव प्रत्याहारान्निके स्तूयते। तस्मात् सर्वान् वेदान् उद्दिश्य, सर्वान् वैदिकान् शब्दान् उद्दिश्य, लौकिकानपि शब्दान् उद्दिश्य लोकवेदोभयसाधारण्येन प्रणीतमिदं शब्दानुशासनं तदारभ्यते इति इदानीम् अस्माभिः दृष्टम्। अथ गौर् इत्यत्र कः शब्दः इत्येवम् आरभ्य शब्दो नाम कः, शब्दानुशासनम् इत्यत्र शब्दानाम् अनुशासनम् इत्युक्तम्। अनुशासनविषयः शब्दः, अनुशासनविषयः शब्दः कः इति प्रथमं तत्र निर्णेतव्यं। शब्देन कः अर्थः विवक्ष्यते, शब्दो नाम कः। यथा गौः, गौरश्वपुरुषो हस्ति, शकुनिर्मृगो ब्राह्मण इत्येवं लौकिकाः शब्दाः उदाहृताः। ते सर्वे शब्दाः भवन्ति, सत्यं। तत्र गौः इत्युच्यमाने
बहवः अर्थाः प्रदीयन्ते। गकारः श्रूयते, औकारः श्रूयते, विसर्गः श्रूयते। एवं तत्प्रतिपाद्यः कश्चित् जन्तुविशेषः प्रतीयते। तस्मिन् जन्तुविशेषे विद्यमानं किञ्चित् सामान्यं प्रतीयते। तस्मिन् जन्तुविशेषे विद्यमानः गुणः प्रतीयते। तेन जन्तुविशेषेण क्रियमाणा क्रिया तत्र बोधविषयो भवति, स्मृतौ आयाति। एवं गौः इत्येवं श्रवणे सति बहवः आशयाः अस्माकं मनसि उपतिष्ठन्ते। तेषु बहुविधेषु अर्थेषु मनसि उपतिष्ठमानेषु पदार्थेषु शब्दः इति शब्देन कं भवान् अभिप्रैति इति प्रश्नः। यः अनुशासनविषयः, यस्य शब्दस्य अनुशासनार्थं प्रवृत्तः भवान् गौः इति श्रवणे सति उपतिष्ठमानेषु बहुषु अर्थेषु सर्वेपि शब्दा वा उत तेषु कश्चिदेकः शब्दो वा इत्येवम् एकैकम् आदाय तत्र विचारयति। तदेव पृच्छति, अथ गौरित्यत्र कः शब्दः? गौः इत्यत्र प्रदीयमानेषु पदार्थेषु कः शब्दः? शब्दशब्दवाच्यः कः? किं यत्तत् सास्नालाङ्गूलकाकुदखुरविषाण्यर्थरूपं स शब्दः? किं यत् तत् सास्नालाङ्गूलकाकुदखुरविषाण्यर्थरूपं, सास्नालाङ्गूलकाकुदखुरविषाणि अर्थरूपं स शब्दः इति प्रश्नः। गौः इति श्रवणे सति सास्ना लाङ्गूल काकुद खुर विषाणवान् कश्चित् पदार्थः मनसि आयाति। सः अर्थः, सः जन्तुविशेषः मांसपिण्डरूपः शब्दो वा चेत् तत्र उच्यते नेत्याः न द्रव्यं नाम तत्। गौः इति शब्दे श्रूयमाणे यः उपतिष्ठते मांसपिण्डः भवदुक्त आकारकः सास्नालाङ्गूलकाकुदखुरविषाणि विषाणवान् कश्चित् पदार्थः मांसपिण्डः यः उपतिष्ठते सः द्रव्यं भवति, न तु शब्दः। तर्हि अन्यः प्रश्नः, यत्तर्हि तद् इङ्गितं चेष्टितं निमिषितं स शब्दः। यदा गौः इति शब्दः श्रूयते तदा न केवलं शवरूपः मांसपिण्डः मनसि आगच्छति, किन्तु कश्चित् लाङ्गूलं चालयति, तत्र कर्णयोः चालनं कुर्वन्, नेत्राभ्यां तत्र निमेषणं कुर्वन् कश्चित् जन्तुविशेषः मनसि आगच्छति इति कृत्वा तेन जन्तुविशेषेण अनुष्ठीयमानाः ते व्यापाराः तदिङ्गितं चेष्टितं निमिषितम् इत्यादयः व्यापाराः शब्दो वा इति चेत् नेत्याः। क्रिया नाम सा, तेन जन्तुविशेषेण अनुष्ठीयमानः व्यापारः क्रिया भवति, न क्रिया शब्दः। तर्हि पुनः पृच्छति, यत्तर्हि तत् शुक्लः नीलः कृष्णः कपिलः कपोतः इति स शब्दः। गौः इति श्रूयमाणे सति एकैकविधः प्रतीतिर्भवति। कस्यचित् तस्य गृहे विद्यमानः शुक्लवर्णविशिष्टः जन्तुविशेषः मनसि आयाति, कस्यचित् कृष्णवर्णविशिष्टः, कस्यचित् कपिलवर्णविशिष्टः। एवं तस्य मनसि एकैकस्य मनसि यः बोधम् आगच्छति, कृष्णवर्णविशिष्टः शुक्लवर्णविशिष्टः इत्येवं तत्र प्रदीयमानः वर्णविशेषः गौः वा इति चेत् सोऽपि न। नेत्याः गुणो नाम सः। गौः इति श्रवणे सति तत्र मनसि आगच्छन् सः वर्णः गुणो भवति, न तु
शब्दशब्दवाच्यः अनुशासनविषयः इति तदुत्तरं। तर्हि पुनः पृच्छति यत्तर्हि तत् भिन्नेषु अभिन्नं छिन्नेषु अच्छिन्नं सामान्यभूतं स शब्दः। तत्र पृच्छति गौः इति श्रवणे सति किञ्चित् द्रव्यं मनसि उपतिष्ठते। यस्य द्रव्यस्य शृङ्गे विद्यते, कर्णौ विद्यते, लाङ्गूलः विद्यते, सास्ना विद्यते, ऊधः विद्यते, तादृशः कश्चित् जन्तुविशेषः शुक्लादिवर्णविशिष्टः कामपि क्रियां कुर्वन्, तादृशः जन्तुविशेषः उपतिष्ठते। तादृशेषु बहुषु बहवः द्रव्यविशेषाः तादृशाः मनसि उपतिष्ठन्ते। तर्हि सर्वेषु तेषु जन्तुविशेषेषु समानतया किञ्चित् तत्र भवति। तच्च भिन्नेषु अभिन्नम्। एकस्यां गवि एकस्मिन् गोद्रव्ये नष्टे सत्यपि अन्यस्मिन् द्रव्ये तदेव सामान्यं विद्यते। एवञ्च बहुषु गोषु सास्नालाङ्गूलकाकुदखुरविषाणवत्सु बहुषु जन्तुविशेषेषु समानतया यद्विद्यते। तत्र भिन्नेषु अभिन्नम् इत्युक्ते तद्द्रव्यं लोके एकमेव चेत् तथा नास्ति। तत्र बहूनि तादृशानि द्रव्याणि विद्यन्ते। एकस्यैव गृहे बहूनि तादृशानि द्रव्याणि विद्यन्ते। बहूनां गृहेषु बहूनि सास्नालाङ्गूलकाकुदखुरविषाणवन्ति विद्यन्ते। एवं भिन्नेष्वपि तेषु द्रव्येषु अभिन्नतया समानतया किञ्चित् विद्यते। एवं तेषु एकस्मिन् तादृशे द्रव्ये नष्टेपि छिन्नेपि पुनरन्यस्मिन् द्रव्ये तदेव विद्यते। तदेतत् सामान्यम् इत्युच्यते, जातिः इत्युच्यते, आकृतिः इत्युच्यते। तदेतत् सामान्यं समानतया प्रति सर्वेषु तादृशेषु द्रव्येषु समानतया प्रतीयमानः सः अर्थः, सः पदार्थः नित्यः, नित्यम् एकम् अनेकानुगतं, नित्यः एकः अनेकानुगतः सः गोपदवाच्यः वा गोशब्दवाच्यः वा सः गोशब्दो वा इति प्रश्नः। तत्र उच्यते सः गोशब्दो नास्ति। अनुशासनविषयः गोशब्दः सः नास्ति। यदिदं सामान्यं भवता उक्तं तत् सामान्यं भवति, तदेव जातिः इत्युच्यते, तदेव आकृतिः इत्युच्यते। तदेव उच्यते नेत्याः आकृतिर्नाम सा। एवञ्च गौरित्यत्र कः शब्दः इति प्रश्नः कृतः। गौः इत्येवं प्रस्तावे क्रियमाणे गकार औकार विसर्गरूपा आनुपूर्वी एकः अर्थः प्रतीय उपतिष्ठते। एवं सास्नालाङ्गूलककुदविषाणवत् द्रव्यम् उपतिष्ठते। तस्मिन् द्रव्ये विद्यमानः शुक्लादयः गुणाः उपतिष्ठन्ते। तेन द्रव्येण अनुष्ठीयमानाः क्रियाः उपतिष्ठन्ते। तादृशेषु बहुषु द्रव्येषु समानतया विद्यमानं नित्यं सामान्यं किञ्चित् जातिरित्येवम् उच्यमानं वस्तु विद्यते। एवं बहुषु उपतिष्ठमानेषु गौः इत्यत्र शब्दः कः इति प्रश्नः। तदेव पृच्छति कस्तर्हि शब्दः। यस्य शब्दस्य अनुशासनम् आरभ्यते स शब्दः कः इति चेत् तत्र उच्यते येन उच्चारितेन सास्नालाङ्गूलकाकुदखुरविषाणिनां सम्प्रत्ययो भवति
स शब्दः शब्दो नाम सः भवति येन उच्चारितेन यस्मिन् उच्चारिते यस्मिन् प्रकाशिते यस्मिन् स्मृते इदानीं पूर्वं ये उक्ताः पदार्थाः द्रव्य गुण क्रिया जातीनां यः समूहः समुदायः सः पदार्थः सास्नालाङ्गूल काकुद खुर विषाणिनां सर्वेषामेषां समुदायरूपः यः पदार्थः तस्य सम्प्रत्ययः बोधः येन उच्चारितेन भवति सः शब्दः स एव अनुशासनविषयशब्दः। तत्र येन उच्चारितेन इत्यत्र उच्चारितेन नाम मुखे यानि स्थानानि भवन्ति ओष्ठ दन्त तालु कण्ठ प्रभृतीनि स्थानानि भवन्ति। तेषु स्थानेषु स्पृष्ट ईषत् स्पृष्ट विवृत संवृतादिभिः यत्नैः उत्पाद्यमानाः ये वर्णाः तेषां वर्णानां समुदायरूपः शब्दः उच्चारितः इत्युच्यते। तथा उच्चारणं नात्र विवक्षितमस्ति। येन उच्चारितेन नाम मुखेन बहिः यथा अन्ये शृणुयुः तथा उत्पादितेन ध्वनिना सम्प्रत्ययो भवति। सः ध्वनिः शब्दः इत्येवमर्थः अत्र न विवक्षितः, किन्तु येन उच्चारितेन इत्यस्य येन प्रकाशितेन इत्यर्थः। यः प्रकाशितः अर्थस्य सम्प्रत्ययं जनयेत्, यः प्रकाशितः यः अभिव्यक्तः अर्थस्य अभिव्यक्तिं प्रति हेतुर्भवति सः शब्दः। यः प्रकाशितः यः अभिव्यक्तः केन अभिव्यक्तः इति चेत् तत्र मुखे तत्तत् स्थाने तत्तत् करणैः ध्वनयः क्रियन्ते। तैः ध्वनिभिः नियतक्रमैः तैः ध्वनिभिः अभिव्यक्तः यः तत्तदर्थस्य अभिव्यक्तिं प्रति हेतुर्भवति सः शब्दः इत्युच्यते। एवञ्च तत्र ध्वनिः वर्तते, शब्दः वर्तते, अर्थः वर्तते। एवञ्च ध्वनेः अर्थस्य च मध्ये यः विद्यते सः शब्दः इत्युच्यते। अयं शब्दः अर्थस्य अभिव्यञ्जकः भवति, ध्वनिना अभिव्यज्यमानः भवति। एवञ्च ध्वनिना अभिव्यज्यमानः यः, ध्वनिना उच्चारितः यः, ध्वनिना प्रकाशितः यः अर्थस्य अभिव्यक्तिं प्रति हेतुर्भवति सः शब्दः। सः कः शब्दः इति चेत् स्फोटरूपः शब्दः इति व्याख्यातारः वर्णयन्ति। महाभाष्यस्य व्याख्यात्रा कैयटेन अयमर्थः स्पष्टं प्रतिपादितः। नादाभिव्यङ्ग्यः स्फोटः अर्थाभिव्यक्तिहेतुः अत्र शब्दशब्देन उच्यते। एवञ्च कस्तर्हि शब्दः इति प्रश्नस्य इदम् एकम् उत्तरं, प्रथमम् उत्तरं। द्वितीयम् उत्तरं वक्ष्यते। येन उच्चारितेन येन अभिव्यक्तेन येन अभिव्यज्यमानेन
न ध्वनिना अभिव्यज्यमानेन येन शब्देन सास्नालाङ्गूलककुदखुरविषाणिनां तादृशानां वस्तूनां सम्प्रत्ययः बोधः भवति सः नादाभिव्यङ्ग्यः अर्थाभिव्यञ्जकः शब्दः भवति स्फोटः भवति इति सिद्धान्तः। कस्तर्हि शब्दः इत्यस्य इदं प्रथमम् उत्तरम्। असौ स्फोटाख्यः शब्दः अनुशासनविषयो भवितुं नार्हति। कुतः? शब्दानाम् अनुशासनम् इत्यत्र वाक्यरूपाणां शब्दानां कथम् अनुशासनं क्रियते? वाक्येभ्यः पदानि अवोध्रियन्ते, वाक्यावयवाः पदानि अवोध्रियन्ते, पदमपि प्रकृतिप्रत्ययरूपेण विभज्य अनुशासनं क्रियते। एवञ्च अनुशासनविषयः शब्दः सावयवो भवति। सिद्धान्ते स्फोटरूपशब्दस्तु निरवयवः भवति। तत्र स्फोटे अवयवाः न सन्ति, वर्णाः न सन्ति इति सिद्धान्तः वाक्यपदीये ब्रह्मकाण्डे विस्तरेण प्रतिपादितः। तस्मात् यद्यपि सः सिद्धान्तः अत्र कस्तर्हि शब्दः इत्यत्र इति प्रश्नस्य उत्तररूपेण प्रथमम् उक्तः, अथापि अनुशासनविषयः शब्दः अन्यः इति कृत्वा द्वितीयमुत्तरमुच्यते। अथवा प्रतीतपदार्थको लोके ध्वनिः शब्दः इत्युच्यते इति। प्रतीतपदार्थकः ध्वनिः एव लोके प्रतीतपदार्थकः ध्वनिः शब्दो भवति। यस्मात् ध्वनेः पदार्थस्य प्रतीतिः भवति, सः ध्वनिः शब्दः भवति। स एव अनुशासनविषयः। तेन अनुशासनविषयभूतेन ध्वन्यात्मकेन शब्देन स्फोटस्य अभिव्यक्तिः भवति। स्फोटः अर्थाभिव्यक्तिं प्रति हेतुर्भवति। तस्मात् स्फोटस्य ग्रहणं प्रति हेतुभूतः वर्णात्मकः अर्थप्रतीतिजनकः, परम्परया अर्थप्रतीतिजनकः यः शब्दः इति लोके प्रसिद्धः ध्वनिः वर्णात्मकः, गकार औकार विसर्गात्मकः, तादृशः शब्दः अत्र शब्दानाम् अनुशासनम् अथ शब्दानुशासनम् इत्यत्र शब्दशब्देन गृह्यते इति तत्र उच्यते। अथवा प्रतीतपदार्थको लोके ध्वनिः शब्दः इत्युच्यते। प्रतीतः पदार्थः यस्मात् सः प्रतीतपदार्थकः इति बहुव्रीहि। तद्यथा ध्वनिशब्दयोः पर्यायेण प्रयोगः प्रसिद्धः इति तत्र दृष्टान्तं दर्शयति। शब्दं गुरु मा शब्दं कारषीः शब्दकारी अयं माणवकः इत्येवं लोके प्रयोगो दृश्यते। शब्दं गुरु इत्युक्ते स्फोटं गुरु इति नार्थः, किन्तु ध्वनिं गुरु इत्यर्थः। एवं मा शब्दं कारषीः इत्युक्ते ध्वनिं मा कारषीः इत्यर्थः। शब्दकारी अयं माणवकः इति कोपेन उच्यते। अयं माणवकः अयं बालः शब्दकारी भवति, अयं तत्र ध्वनिं करोति, वृथा ध्वनिं करोति इत्येवं ध्वनिशब्दयोः पर्यायेण प्रयोगः लोके दृष्टः। ध्वनिं कुर्वन्नेवम् उच्यते। तस्मात् ध्वनिशब्दः अतः अनुशासनविषयः शब्दः ध्वन्यात्मकः इति अस्माभिः स्वीकर्तुं शक्यते। इदानीं किं किम् उक्तम्? अथ शब्दानुशासनम् इत्येवं शास्त्रस्य प्रधानं प्रयोजनं। शब्दानाम् अनुशासनमेव अस्य शास्त्रस्य प्रधानं प्रयोजनम् इति प्रथमम् अभिहितं। तदनन्तरं
केषां शब्दानाम् अनुशासनम् इति जिज्ञासायां लौकिकाः शब्दाः वैदिकाश्च शब्दाः उभयेपि अस्मिन् शास्त्रे अनुशिष्यन्ते इत्युक्तं। तदनन्तरं संशयो जातः, अनुशासनविषयः सः वैदिको वा लौकिको वा शब्दः, तत्र शब्दो नाम कः इत्येवं विचारः कृतः। तत्र तत्तत् शब्दे श्रूयमाणे ये ये उपतिष्ठन्ते ते सर्वे शब्दाः भवन्ति वा न भवन्ति इति प्रतिपादितं। द्रव्यस्य शब्दत्व अनुशासनयोग्यशब्दत्वं नास्ति, एवं क्रियायाः शब्दत्वं नास्ति, गुणानां शब्दत्वं नास्ति, जातेः शब्दत्वं नास्ति इत्येवं प्रतिपाद्य स्फोटशब्दः इति यद्यपि सिद्धान्तः, तथापि स्फोटात्मकस्यापि शब्दस्य अनुशासनयोग्यत्वं नास्ति इति च दृष्ट्वा अनुशासनयोग्यः शब्दः कः इति चेत् तत्र वर्णात्मकः ध्वन्यात्मकः शब्द एव आनुपूर्वी, तत्तद्वर्णानुपूर्वी भवति। नियता या आनुपूर्वी, यस्याम् आनुपूर्व्याम् उच्चारितायां श्रुतायां तत्र स्फोटस्य अभिव्यक्तिः जायते, सः स्फोटः अभिव्यक्तः सन् अर्थस्य अभिव्यक्तिं प्रति कारणं भवति। तादृशी आनुपूर्वी शब्दः। तत्र गौः इत्यत्र गकार औकार विसर्गरूपाया आनुपूर्वी, सा आनुपूर्वी शब्दः। अश्वः इत्यत्र अकार शकार वकार अकार विसर्गरूपाया आनुपूर्वी स शब्दः। तस्याम् आनुपूर्व्यां श्रुतायां तस्याम् आनुपूर्व्याम् उच्चारितायां तस्याः आनुपूर्व्याः श्रोतुः बुद्धौ कश्चित् अन्यः पदार्थः अभिव्यज्यते, सः स्फोटः भवति। तेन तस्मिन् स्फोटे च अभिव्यज्यमाने अर्थः अभिव्यज्यते। एवञ्च अर्थाभिव्यञ्जकः यः स्फोटः, तदभिव्यञ्जकः यः ध्वनिः, सः ध्वनिरेव अनुशासनविषयशब्दः इति इदानीम् एतावता उपन्यासेन प्रतिपादितम्। इदानीं कानि पुनः शब्दानुशासनस्य प्रयोजनानि इति। शब्दानुशासनस्य प्रयोजनानि, शब्दानाम् अनुशासनं शास्त्रस्य प्रयोजनं। शास्त्रं किमर्थम् इति पुनः तत्र प्रयोजनानि तत्र विव्रियन्ते। तत्र उच्यते रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति पञ्च प्रधानप्रयोजनानि प्रमुखप्रयोजनानि उच्यन्ते। तदनन्तरम् आनुषङ्गिकानि अन्यपि प्रयोजनानि वक्ष्यन्ते। तत्र इतः परं रक्षार्थं शब्दानुशासनमध्येयम् इत्युक्ते अथ शब्दानुशासनम् इत्यत्र शास्त्रकृता शब्दानुशासनं किमर्थं, शास्त्रमिदं किमर्थं प्रणीतम् इत्युक्ते शब्दान् अनुशासितुम् इच्छन् आचार्यः शास्त्रमिदं प्रणिनाय। तस्य शास्त्रस्य कानि प्रयोजनानि इति चेत् रक्षा, ऊहः, आगमः, लघु, असन्देहः इति पञ्च प्रयोजनानि परिगणितानि भाष्यकृता। रक्षार्थं व्याकरणमध्येयम्, वेदानां रक्षार्थं व्याकरणमध्येयम्, एवम् ऊहार्थं व्याकरणमध्येयम्, आगमार्थं व्याकरणमध्येयम्, लघ्वार्थं व्याकरणमध्येयम्, असन्देहार्थं व्याकरणमध्येयम् इत्येवं पञ्च प्रयोजनानि। तेषु एकैकं प्रयोजनं पृथक् तत्र विवरिष्यते। तदनन्तरं पुनरपि त्रयोदश आनुषङ्गिकप्रयोजनान्यपि वक्ष्यन्ते। तद् अग्रिम कक्षाय तस्य पाठः भविष्यति। गुरुभ्यो नमः।